ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरुच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 31तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 31 पाठे तत्र अस्वाङ्गपूर्वपदाद्वा इति सूत्रम् अस्माभिः पठितं। तत्र अस्वाङ्गपूर्वपदं यद्वर्तते क्तान्तं बहुव्रीहौ तस्मात् विकल्पेन ङीष् भवति। पूर्वसूत्रेण अर्थात् बहुव्रीहेश्चान्तोदात्तात् इत्यनेन सूत्रेण विकल्पेन प्राप्ते नित्ये प्राप्ते एतेन सूत्रेण विकल्पः तत्र विहितः। परन्तु पूर्वपदं स्वाङ्गवाचकं न भवेत्। अतः तत्र सुरापीति सुरापीता इति रूपद्वयं साधितं। ततश्च अग्रे उक्तम् अन्तोदात्तात् किं वस्त्रच्छन्न इत्यस्ति। एवं खलु अत्र अन्तोदात्तत्वं नास्ति इति कृत्वा ङीप् न भवति। ङीप् इति न ङीष् इति न भवति। तदनन्तरम् अनाच्छादनात् तदेव जातिकालसुखादिभ्यो अनाच्छादनात् क्तो कृतमिति इति सूत्रेण तत्र उदात्तनिषेधः भवति। अतः प्राक्तनसूत्रेणापि ङीष् न भवति इति मूले एव उक्तम्। एवं खलु वस्त्रच्छन्ना इत्येव रूपं भवति इति भावः। ततः स्वाङ्गाच्चोपसर्जनादसंयोगोपदहात् इति सूत्रम् अस्माभिः आरब्धम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। असंयोगोपधम् उपसर्जनं यत्स्वाङ्गं तदन्तात् अदन्तात् प्रातिपदिकात् वा ङीष् एतेन विकल्पेन ङीष् क्रियते। ततः केशान् अतिक्रान्त अतिकेशा इति रूपद्वयं भवति। एवमेव चन्द्रमुखी चन्द्रैव मुखं यस्याः सा चन्द्रमुखी इत्यपि भवति, चन्द्रमुखा इत्यपि भवति खलु। प्रकृते तत्र स्वाङ्गवाचकत्वं केशमुख इति शब्दद्वयस्य भवति इति कृत्वा सूत्रस्य कृते यदपेक्षितं तत्सर्वम् अत्र अस्ति। यतोहि स्वाङ्गवाचकः शब्दः अत्र समस्तपदस्य अन्ते वर्तते इति। तत्र संयोगः यदि भवति नाम संयोगोपदः यदि शब्दः भवति तर्हि तदा तु स्वाङ्गवाचकत्वे सत्यपि ङीष् न भवति इति तत्र प्रत्युदाहृतं सुगुल्फा इति। तत्र अनुपसर्जनः यदि शब्दः तर्हि तु शिखा एव भवति इति। उपसर्जनात् एव तत्र अयं विकल्पः ङीष् विकल्पः। तदनन्तरं स्वाङ्गं त्रिधः भवति, नाम त्रिप्रकारकं भवति इति तत्र भाष्ये या कारिका उक्ता तां कारिकां पुरस्कृत्य विवरणम् आरब्धं। तस्याः कारिकायाः पूर्वार्धम् अस्माभिः गते पाठे पठितं।
तत्र अद्रवं मूर्तिमत्स्वाङ्गं प्राणिस्थम् अविकारजम् इति पठितम्। अद्रवं स्वाङ्गं भवति, अतः सुस्वेदा इत्यत्र टावेव स्वेदशब्दस्य स्वाङ्गवाचकाभावात्। तद् मूर्तिमत्वं भवतु, द्रवं न भवतु सत्यं, परन्तु मूर्तिमत्वमपि तस्य अपेक्षितम्। अत एव सुज्ञान इत्यादिषु ङीष् न, कुतः ज्ञानशब्दस्य स्वाङ्गवाचकत्वं न भवति, मूर्तिमत्वं तस्य न भवति, सः बुद्धिगतः कश्चन सूक्ष्मः विषयः। एवं खलु। तदनन्तरं सुमुखा शाला इत्यत्र शाला प्राणवती नास्ति, तत्र उक्तं प्राणिस्थं, नाम प्राणिनी भवेत् तद् अङ्गं यत् स्वाङ्गत्वेन अत्र उच्यमानं वर्तते। अतएव सुमुखा शाला इत्यत्र स्वाङ्गवाचकत्वाभावात् ङीष् न भवति, टावेव भवति इति। यतोहि शाला प्राणवती न भवति। शाला तु जडपदार्थैः निर्मितः कश्चन तत्र गृहविशेषः एव। अपि च स्वाङ्गं विकारजं भवितुं नार्हति। अत एव सुशोभा इत्यत्र ङीष् न, अपि तु टावेव। शोभनः शोभः नैव, अधिकः, सु इति अधिक अर्थे अपि प्रयुज्यते। अधिकः शोभः यस्यां सा सुशोभा इत्येव भवति, सुशोभी इति तु न भवति। सम्यक्। ततः तत्र अयं पूर्वार्धः श्लोकस्य पठितः। तत्र गतपाठस्य अन्त्यव्याख्यायाः पङ्क्तयः इत्थमासन्। अप्राणिस्थत्वादिति न च स्वाङ्गत्वमिति शेषः, अविकारजम् इत्यस्य प्रयोजनमाह सुशोभेति, सु अधिकः शोभः वयतुः यस्याम् इति विग्रहः। शोभस्तु श्वयथुः इत्यमरः, विकारजत्वादिति रोगजत्वादित्यर्थः, न स्वाङ्गत्वमिति शेषः इति। एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना तदेव अग्रिमः पाठः आरब्धव्यः। गतपाठः तु तदेव षडुत्तरशततमः पाठः प्रवृत्तः। अधुना तावत् क्षन्तव्यः, गतपाठस्तु 31 पाठः प्रवृत्तः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्य अस्माकं क्रमे 32 पाठः अथवा 32तमः पाठः आरब्धो भवति। तत्र व्याख्याता किं कथयति अग्रे पश्यामः। अतस्थं तत्र दृष्टं चेति, मूले उक्तं खलु, अतस्थं तत्र दृष्टं च। अस्य व्याख्यानं करोति। द्वितीयं स्वाङ्गलक्षणम्, इदं द्वितीयं स्वाङ्गलक्षणमस्ति। प्रथमम् अस्माभिः श्लोकार्थेन पठितम्। अतस्थं तत्र दृष्टं च इति तृतीये पादे द्वितीयं लक्षणं वर्तते। चतुर्थे पादे च तृतीयं लक्षणं वयं पठिष्यामः। श्लोकार्धे श्लोकस्य पूर्वार्धे तावत् एकमेव लक्षणं तत्र अस्माभिः पठितं। कथयति, तच्छब्देन प्राणी परामृश्यते, प्राणिस्थम् इत्युक्तं खलु। अतः प्रकृते तच्छब्देन प्राणिनः परामर्शः भवति, नाम प्राण्यर्थः अवगन्तव्यः तच्छब्देन। अतत्स्थं नाम अप्राणिस्थं, तत्र प्राणिनि दृष्टं यत् तदपि स्वाङ्गम् इत्यर्थः। एवं खलु, एवं खलु। नाम अप्राणिस्थं, तत्र प्राणिनि कदाचित् दृष्टं भवति यत् तदपि स्वाङ्गं भवति। उदाह्रियते, उदाहरणेन स्फुटीभविष्यति।
सुकेशी सुकेशा वा रथ्या इति अव्याप्तिदोषः यः पूर्वम् आगतः आसीत् खलु तस्यापि अत्र परिहारः भविष्यति। कथयति रथ्यास्थानां केशानां प्राणिस्थत्वाभावात् पूर्वलक्षणेन स्वाङ्गत्वात् स्वाङ्गत्व असिद्धेः लक्षणान्तरमिति भावः। एवं खलु न तत्र रथ्यास्थानं रथ्यायां तिष्ठन्ति ये केशाः ते रथ्यास्थाः केशाः, नाम रथ्यायां योजिताः वर्तन्ते ये केशाः तेषां केशानां प्राणिस्थत्वाभावात् नाम प्राणिनि न सन्ति ते वर्तमाने केशाः। रथ्या प्राणी न भवति, प्राणवती न भवति। एवं खलु अतः तत्र रथ्यादि रथानां समूहः इत्यपि भवति। गतपाठे अपि उक्तमासीत्। किञ्च वीथिविशेषः अपि भवति। वीथिः इत्यपि तस्य अर्थः भवति। तत्र रथ्या नाम रथानां समूहविशेषः यः वर्तते तेषु अलङ्करणाय तस्मिन् समूहे अथवा रथेषु अलङ्करणाय योजिताः ये केशाः वर्तन्ते ते केशाः तेषु रथेषु अथवा तासु रथ्यासु वर्तन्ते यदि अथवा तस्यां रथ्यायां वर्तन्ते यदि तर्हि सा रथ्या या अस्ति सा तु प्राणवती नास्ति, परन्तु ते केशाः क्वचित् कदाचित् प्राणिषु आसन्। तेषां केशानां प्राणिषु कर्तनं कृतं, प्राणिषु पृथक्करणं कृत्वा रथ्यासु अथवा रथ्यायां ते केशाः स्थापिताः क्षिप्ताः वा। वीथिश्चेत् क्षिप्ताः, रथानां समूहः इत्यर्थः यदि स्वीक्रियते तर्हि स्थापिताः अलङ्करणादिनिमित्तं। तर्हि कदाचित् प्राणिनि आसन्, परन्तु अधुना प्राणिनि न वर्तन्ते। अतस्थं तत्र दृष्टञ्च। एवं खलु अप्राणिस्थं नाम अप्राणिस्थं तद्भवति, परन्तु प्राणिनि कदाचित् दृष्टं भवति। एवं खलु अतः तस्यापि स्वाङ्गत्वं वक्तव्यम्। अतः एव सुकेशी सुकेशादि विकल्पेन ङेषु भवति। सुकेशी सुकेशा वा रथ्या इति। एवं खलु कथयति उक्तलक्षणम् उदाहरणे योजयति। अप्राणिस्थस्यापि इति मूले पश्यन्तु। अप्राणिस्थस्यापि प्राणिनि दृष्टत्वात् नाम अधुना अप्राणिनि वर्तन्ते एते केशाः, परन्तु कदाचित् प्राणिनि एते दृष्टाः वर्तन्ते। एवं खलु इति कृत्वा स्वाङ्गत्वम् एतादृशस्यापि भवति। यत् अधुना अप्राणिनि वर्तते, परन्तु कदाचित् कस्मिंश्चित् प्राणिनि आसीत्, तदपि स्वाङ्गं भवति। यथा अत्र केशाः एते वर्तन्ते, शोभनाः केशाः यस्याः रथ्यायाः, तर्हि एते केशाः अधुना अप्राणिनि वर्तन्ते। रथ्या काचित् अप्राणि वर्तते, नाम तस्यां प्राणाः न वर्तन्ते मानवः, परन्तु तत्र कदाचित् वा प्राणिनि आसन्ते केशाः। अतः एतादृशस्यापि स्वाङ्गत्वं भवति। तदेव कथयति अग्रे। इदानीं प्राणिस्थत्वाभावेपि कदाचित् प्राणिस्थत्वात् अपि स्वाङ्गत्वम् इत्यर्थः इति द्वितीयं लक्षणम् अस्माभिः पठितम्। तृतीयं लक्षणं कथयति तेन चेत् तत् तथा युतम् इत्युक्तम्। व्याख्याता कथयति तृतीयं स्वाङ्गलक्षणम् इदं तृतीयं स्वाङ्गलक्षणं भवति। कथयति अत्र भाष्ये स्वाङ्गम् अप्राणिनोऽपि इति शेषः पूरितः। चेत् इति यदर्थे
तेन चेत् तथा युतम् इति प्रायः भाष्ये नास्ति, अथवा भाष्ये एवं तत्र स्वाङ्गमप्राणिनोऽपि तथा चेत् पादपूर्तिः न भवति। तथापि इदं योजितम् अस्ति अत्र सूत्रे, अयं शेषः पूरितः वर्तते। स्वाङ्गम् अप्राणिनोऽपि इति, परन्तु मूले किमुक्तं, तेन चेत् तथा युक्तं। चेत् इति यदर्थे, कोऽर्थः? तेन चेत् तथा युतम् इत्यस्य अर्थः कः, तत् कथयति अग्रे। तेन प्राणिस्थेन स्तनाद्यङ्गाकृतिकावयवविशेषेण तद् अप्राणिनि द्रव्यं प्रतिमादि तथा प्राणिद्रव्यवत् युतं सम्बद्धं यति तदा तत् स्तनाद्याकृतिकम् अप्राणिनोऽपि स्वाङ्गम् इत्यर्थः। कोऽर्थः? अर्थात् तत्र प्राणिनः कस्यचित् अङ्गं तु नास्ति, परन्तु प्राण्यङ्गवत् दृश्यमानं वर्तते। प्राणिनि यथा अङ्गं भवति तद्वत् अत्रापि आकृतिः वर्तते। अतः अप्राणिनमपि प्राणिवत् करोति, प्राणिवत् दर्शयति यत्, तत् अपि स्वाङ्गं भवति। पुनः पश्यन्तु, व्याख्यात्र उक्तं तेन प्राणिस्थेन स्तनाद्यङ्गाकृतिकावयवविशेषेण, नाम प्राणिनि यद्भवति स्तनादिकम्, एवं खलु, तद् अप्राणिनि द्रव्यं प्रतिमादि, तद् अप्राणिद्रव्यं प्रतिमादि, प्रतिमादि यद्भवति तस् प्रतिमायामपि स्तनाकृतिः निर्मीयते खलु, तथा प्राणिद्रव्यवत् युतं सम्बद्धं यदि प्राणिद्रव्यवत् अत्र सम्बद्धं यदि भवति, युतम् इत्यस्य अर्थं करोति, सम्बद्धं यदि भवति, तदा तत् स्तनाद्याकृतिकम् अप्राणिनः अपि स्वाङ्गं। तर्हि स्तनादि आकृतियुक्तं यत् अप्राणी भवति तस्य अप्राणिनः अपि स्वाङ्गत्वं भवति इति भावः। उदाहरणेन इतोपि स्पष्टीभविष्यति। सुस्तनी सुस्तना वा प्रतिमा इति मूले उक्तं खलु, विग्रहं प्रदर्शयति। सु अर्थात् शोभनौ, स्तनौ, स्तनाकृती, अवयवौ यस्याः इति विग्रहः। कथयति, प्रतिमागतयोः स्तनाकृतिकावयवयोः कदाचिदपि प्राणिस्थत्वाभावात्, एवं खलु, नाम प्रतिमायां या आकृतिः वर्तते, स्तनाद्याकृतिः या वर्तते, सा आकृतिः नाम तदेव सैव आकृतिः प्राणिनि तु न भवति खलु। कथयति, प्राण्यन्त्रे अदृष्टत्वाच्च, प्राण्यन्त्रे च सा आकृतिः यथावन्न दृश्यते। पूर्वलक्षणद्वयस्यापि अप्रवृत्तेः लक्षणान्तरमिदं, नाम पूर्वलक्षणद्वयं यदुक्तं, किम्, अद्रवं मूर्तिमत्स्वाङ्गं प्राणिस्थम् अविकारजम् अतत्स्थं तत्र दृष्टञ्च इति अस्ति। नाम प्राणिनि यथा दृष्टं तद्वद् अत्रापि दृश्यमाना वर्तते यः आकृतिविशेषः तदाकृतिमत् यत् भवति तस्यापि स्वाङ्गत्वं वक्तव्यम् इति भावः। अतः एषा प्रतिमा या वर्तते तस्यां यथा कस्मिंश्चित् प्राणवति अथवा कस्याञ्चित् प्राणवत्यां यथा स्तनाकृतिः भवति तद्वद् अस्यां प्रतिमायामपि स्तनाकृतिः वर्तते इति कृत्वा एषा प्रतिमापि स्वाङ्गत्वं भजते। अतः तत्र स्वाङ्गवाचकात् ङीषः विकल्पः भवति। सुस्तनी सुस्तना इति रूपद्वयं भवति इति भावः। एवं खलु। अग्रे कथयति, अथोदाहरणे लक्षणं योजयति। प्राणिवदिति मूले उक्तं खलु, प्राणिवत् प्राणिसदृशे स्थितत्वात्।
नाम तेन चेत् तथा तेन चेत् तथा युतमिति यदुदाहरणमुक्तम् इति यद् लक्षणमुक्तं तद् अत्र लक्षणं योजयन्नस्ति मूले प्राणिवत् प्राणिसदृशे स्थितत्वात् इति। प्राणिवत् या आकृतिः वर्तते तत् प्राणिसदृशे प्रतिमाविशेषे तिष्ठति इति भावः कथ्यते। सप्तम्यन्ताद्वतिः प्राणिनि इव इति भावः कथयति। प्राणिवत् प्राणिसदृशे प्रतिमादिद्रव्ये स्थितत्वात् स्वाङ्गम् इत्यर्थः। एवं खलु। अग्रे कथयति न च कल्याणपाणिपादेति बहुव्रीहावपि ङीष् स्यात् इति वाच्यं। कल्याणपाणिपादा इति अस्ति किमपि। कल्याणं पाणिपादं यस्याः इति बहुव्रीहौ अपि ङीष् स्यात् इति वाच्यं। कुतः? अस्वाङ्गपूर्वपदाद्वा इति अनुवृत्तेः। अस्वाङ्गपूर्वपदात् वा इति अत्र अनुवर्तते इति भावः। नाम पूर्वपदं तत्र स्वाङ्गवाचकं न भवेत् यदि, तर्हि ततः विकल्पेन भवति इति खलु। नैव, पूर्वपदं स्वाङ्गवाचकम् अपेक्षितं तदा विकल्पेन भवति। एवं यदि स्वाङ्गवाचकं न भवति तदा न, तदा टाबेव इति भावः। एवं खलु। अत एव तत्र सुरापीति सुरापीता इति साधितं खलु, वा न वा? यतोहि सुरा इति तत्र स्वाङ्गवाचकत्वं नास्ति, न भजते इति भावः। कथयति अत्र हि पाणिपाद इति समुदायः न स्वाङ्गं किन्तु स्वाङ्गसमुदायः एव। एवं खलु। यत्तु स्वाङ्गं पाद इति न तु तत् अस्वाङ्गात् पूर्वपदात् परम् पाणिपदेन व्यवधानात्। पाणि इति पदेन व्यवधानं मध्ये वर्तते। तथा च स्वाङ्गस्य पादस्य अस्वाङ्गात् पूर्वपदात् कल्याणशब्दात् परत्वाभावान् न ङीष् इति भाष्ये स्पष्टम् इति कथयति। इति विचारः मूले नास्ति, तथापि तत्र उक्तं खलु। नाम कल्याणपाणिपादा इत्यत्र बहुव्रीहावपि ङीष् स्यात् इति। तर्हि तत्र उक्तम् अस्वाङ्गपूर्वपदात्, नाम पूर्वपदं यद् वर्तते तद् स्वाङ्गवाचकं न स्यात् इति खलु। तस्य अत्र अनुवृत्तिः भवति। अत्र च अस्माभिः यानि उदाहरणानि दृष्टानि सर्वत्रापि तत्र पूर्वपदं स्वाङ्गवाचकं नास्ति। एवं खलु। तत्र स्वाङ्गपूर्वपदाद् वा इत्यस्य कः अर्थः कृतः पूर्वम्? अस्वाङ्गं यत् पूर्वपदं तस्मात् परं यत् क्तान्तं तदन्तात् बहुव्रीहेः ङीष् वा स्यात् इति उच्यते खलु। न अस्वाङ्गं यत् पूर्वपदम् अस्वाङ्गम् अपेक्षितं, स्वाङ्गं नापेक्षितं, वा न वा? तर्हि अत्र कल्याणपाणिपाद इत्यत्र पूर्वपदत्वं पाणि इत्यस्यापि अस्ति वा अथवा कल्याण इत्येतस्य वक्तव्यं वा इति अत्र द्रष्टव्यं। कल्याणं पाणिपादं, यत् पाणिपादम् इत्यत्र समाहारः वक्तुं शक्यते। एवं खलु। तर्हि अत्र कुतः ङीष् वारितः इति चेत् अस्वाङ्गपूर्वपदाद् वा इत्यनुवृत्तेः तस्य अनुवर्तनं भवति। नाम पूर्वपदं यद् अस्ति तत् पूर्वपदम् अस्वाङ्गं भवेत्, स्वाङ्गं न भवेत् इति भावः। एवं खलु। तर्हि पाणि इति पाद इति शब्दात् पूर्वं पाणि इति शब्दः स्वाङ्गवाचकत्वं भजते इति वा पश्यामः। कथयति अत्र हि पाणिपाद इति समुदायो न स्वाङ्गं, नाम समुदायः स्वाङ्गं नास्ति। कुतः? किन्तु स्वाङ्गसमुदायः एव। एवम् नाम पाणिपादम् इति समुदायः स्वाङ्गं नास्ति, किन्तु स्वाङ्गसमुदायः वर्तते इति। तर्हि स्वाङ्गसमुदाये स्वाङ्गे च कः भेदः? अस्तु पश्यामः। यत्तु स्वाङ्गं पाद इति न तु तत् अस्वाङ्गात् पूर्वपदात् परम्। एवं
पाणिशब्देन व्यवधानं, यतोहि पाणि इति शब्दः यः वर्तते सः स्वाङ्गवाचकः वर्तते। अस्वाङ्गवाचकात् परतः अपेक्षितः। अस्वाङ्गवाचकश्च कल्याण इति भवति पूर्वं, परन्तु पाणिशब्दः मध्ये अस्ति, तेन व्यवधानं कृतं वर्तते इति भावः। तथा च स्वाङ्गस्य पादस्य अस्वाङ्गात् पूर्वपदात् कल्याणशब्दात् परत्वाभावान् नङीष् इति भाषे। एवम् अपेक्षितानि निमित्तानि अत्र न लभ्यन्ते, अतः एव प्रकृते ङीष् न भवति। अतः कल्याणपाणिपादा इत्येव भवति इति भावः इति मूले अनुक्तोऽपि कश्चन विचारः अत्र उक्तः, यश्च अस्माभिः बुद्धौ स्थापनीयः अथवा स्थापयितुं यत्नः विधेयः। यतोहि सर्वं यदि त्रिविधं स्वाङ्गलक्षणं पठितं गतसूत्रस्यापि बोधः अस्ति, तर्हि अयमपि विचारः अवगन्तुं नूनं शक्यते, क्लेशो नास्ति। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रं भवति नासिकोदरौष्ठजङ्गा दन्तकर्णशृङ्गाच्च। पुनः पठामि, नासिकोदरौष्ठजङ्घा दन्तकर्णशृङ्गाच्च इति। तत्र सूत्रे द्वे पदे भवतः। एकं तु नासिकोदरौष्ठजङ्घा दन्तकर्णशृङ्गात् इति भवति पञ्चम्यन्तं, च इति अव्ययपदम्। तत्र नासिका च उदरञ्च ओष्ठश्च जङ्घा च दन्तश्च कर्णश्च शृङ्गञ्च नासिकोदरौष्ठजङ्घा दन्तकर्णशृङ्गं समाहारद्वन्द्वः भवति। तस्मात् नासिकोदरौष्ठजङ्घा दन्तकर्णशृङ्गात् इति। ततः प्रकृते ज्ञाप्रातिपदिकात् इत्यस्मात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इति एते अधिकाराः अनुवर्तन्ते। अन्यतो ङीष् इत्यतः ङीष् इति अनुवर्तते इति व्याख्यातापि कथयति। ततः पूर्वं कथयन्नस्ति अस्वाङ्गपूर्वपदात् इत्यतः वा इति। अन्यतो ङीष् इत्यतः ङीष् इति च अनुवर्तते। तदाह एभ्य इति सूत्रार्थः द्रष्टव्यः। एभ्यः वा ङीष् स्यात् इति। एभ्यः शब्देभ्यः विकल्पेन ङीष् भवति। कथयति उपसर्जनभूतनासिकादिशब्दान्तेभ्यः इत्यर्थः। पूर्वसूत्रात् उपसर्जनात् इत्यनुवृत्तेः। एवं खलु, स्वाङ्गात् चोपसर्जनात् संयोगोपधात् इत्यतः इति भावः। अग्रे कथयति ननु स्वाङ्गाच्च इति पूर्वसूत्रेण एव सिद्धे किमर्थम् इदम् इत्यत आह। एवं खलु, प्राक्तनसूत्रेणैव साधयितुं शक्यते खलु। स्वाङ्गवाचकत्वम् एतेषां शब्दानां वर्तते खलु, अतः इदं सूत्रं कुतः आरभ्यते इति चेत् कथयति आद्ययोरिति। मूले उक्तं खलु आद्ययोः बहुवचनलक्षणो निषेधः बाध्यते। बहुवचनलक्षणः निषेधः अग्रे वक्ष्यते न क्रोडादि बह्वचः इति। अतः कथयति व्याख्याता कथयति नासिकोदरशब्दयोः नाम आद्यशब्दद्वयं वर्तते नासिका उदर शब्दयोः विषये क्रोडादिबह्वचः इति निषेधः प्राप्तः, सः अनेन ङीष् विकल्पविधिना बाध्यते इत्यर्थः। सम्यक् कथयति बह्वचलक्षणनिषेधस्तु सुजघन इत्यादौ सावकाश इति भावः, तत्र तस्य प्रयोजनमस्ति। एवं खलु। अग्रे कथयति ननु सहनासिका अनासिका सहोदरा अनुदरा इत्यत्र सहनै विद्यमानपूर्वाच्च अग्रे पठिष्यते सूत्रम् इति निषेधोऽपि अनेन बाध्यताम्। एवं खलु, तस्य निषेधस्यापि एतेन बाधः भवतु। अतः सहनासिका अनासिका सहोदरा अनुदरा
इत्यपेक्षया तत्र नाम इमानि अपि भवेयुः, परन्तु पक्षे ङीष् अपि स्यात्। ङीषः निषेधः यः तेन उच्यते सः अत्र न प्रवर्तेत इति भावः। एवं खलु कथयति। बाध्यताम् इत्युक्तं खलु इति निषेधोऽपि अनेन बाध्यतां सहनै इत्यस्य सहनै विद्यमानपूर्वाच्च इत्यस्य खलु सहनै इत्यस्य सकेशा अकेशा इत्यादौ सावकाशत्वात् इत्यतः आह। नाम तस्य तु अन्यत्र प्रयोजनमस्ति इत्यतः आह। किम् आह? पुरस्तादिति। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्यर्थः। कथयति ततश्च सहनै विद्यमानपूर्वाच्च इति निषेधः न क्रोडादिसूत्रेण व्यवहितत्वात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इत्यनेन बाधन्नार्हति इत्यर्थः। एवं खलु पुरतः वर्तते नासिकोदरौष्ठजङ्घः, मध्ये वर्तते नक्रोडादिबह्वचः, तदनन्तरं वर्तते सहनै विद्यमानपूर्वाच्च। अतः नक्रोडादिबह्वचः इति उत्तरतः विद्यमानं विधिमेव बाधते, न तु अनन्तरं विद्यमानं विधिमपि बाधते इति भावः। सम्यक्। अतः सहनासिका, अनासिका, सहोदर, अनुदर इत्यादीनि एव रूपाणि इत्यादयः एव प्रयोगाः अपेक्षिताः वर्तन्ते। सहनासिकी, अनासिकी, सहोदरी, अनुदरी इत्यादयः प्रयोगाः नापेक्षिताः इति भावः। अतएव उक्तं खलु मूले पुरस्तादपवादन्यायात् इति। अचिरेणैव नक्रोडादिबह्वचः सहनै विद्यमानपूर्वाच्च इति सूत्रद्वयमपि पठिष्यते। अग्रे कथयति व्याख्याता ओष्ठादिपञ्चकस्य प्रयोजनमाह। ओष्ठादीनामिति मूले उच्यते खलु ओष्ठादीनां पञ्चानां तु असंयोगोपदहात् इति पर्युदासे प्राप्ते मध्ये पर्युदासे प्राप्ते वचनं मध्ये अपवादन्यायात्। मध्ये अपवादन्यायविषये कथयिष्यति व्याख्याता। अधुना आदौ कथयन्नस्ति। ओष्ठादीनां पञ्चानां कति सन्ति? ओष्ठजङ्घादन्तकर्णशृङ्ग। एवं खलु कथयति सुगुल्फ इत्यादौ असंयोगोपदहात् इत्यस्य सावकाशत्वात् इति भावः। एवं खलु तर्हि अत्र तद् असंयोगोपदहात् क्व उक्तं? स्वाङ्गाच्चोपसर्जनादसंयोगोपदहात् एतेन ङीष न प्राप्नोति स्म। एवं खलु अतः कुतः संयोगोपदहाः एते वर्तन्ते सर्वेपि। अतः अत्रापि विकल्पेन ङीष् भवतु, तदर्थम् अत्र पाठः कृतः इति भावः। अग्रे कथयति ननु सहोष्ठा अनोष्ठा इत्यादौ सहनै विद्यमानपूर्वाच्च इति निषेधोऽपि अनेन बाध्यतां वा न वा इत्यतः आह। मध्ये अपवादेति। मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति न्यायात्। द्वयोः उत्सर्गयोः मध्ये यदि अपवादः स्थितः वर्तते तर्हि सः अपवादः विधिमेव बाधते, न तु उत्तरतः विधिम् इत्यर्थः। अत्र पूर्वोत्सर्गः वर्तते स्वाङ्गाचोपसर्जनादसंयोगोपदहात्, तस्य बाधः एतेन क्रियते, परन्तु उत्तरतः वर्तते यः उत्सर्गः सहनै विद्यमानपूर्वाच्च तस्य बाधः न क्रियते इति एतेन न्यायेन। कः न्यायः? मध्येपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान् इति भावः। तदेव च मूले अपि उक्तम् ओष्ठादीनां पञ्चानां तु असंयोगोपदहात् इति पर्युदासे प्राप्ते वचनं मध्ये अपवादन्यायात् इति। सम्यक्। अग्रे कथ्यते व्याख्याता अग्रिमपङ्क्तेः अवतरणिकां निबध्नाति। कथयति ननु नासिकोदरौष्ठ जङ्घादन्तकर्णशृङ्गाच्च इति अस्ति खलु सूत्रं। कथयति इति ङीष् विकल्पः तुङ्गनासिकी इत्यादौ सावकाशः। सहनै विद्यमानपूर्वाच्च इति निषेधस्तु सहकेश इत्यादौ सावकाशः। सहनासिका इत्यादौ तु उभयप्राप्तौ कतरस्य बाधः इत्यतः आह। सहनैलक्षणस्त्विति मूले उक्तं खलु
सहमयीलक्षणस्तु प्रतिषेधः परत्वात् अस्य बाधकः। नाम यत्र एकत्रैव उभयोः युगपत्प्राप्तिः वर्तते तत्र तु परत्वात् सहनैविद्यमानपूर्वाच्च इति नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च इति प्रबाध्य प्रवर्तते इति भावः। अस्य नाम कस्य नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च इति ङीषविकल्पस्य इति भावः। सम्यक्। अग्रे कथयति व्याख्याता। तुङ्गनासिकी तुङ्गनासिका इति तदेव अत्र तुङ्गम् इव नासिकाः अथवा तुङ्गे नैव तुङ्गे नासिके यस्याः अथवा तुङ्गा नासिका यस्याः सा तुङ्गनासिका बहुव्रीहि समासः भवति तुङ्गानासिका इति भवति। ततः तुङ्गा इत्यस्य पुंवदभावः वक्तव्यः तुङ्ग इति आगच्छति एवं खलु। केन स्त्रियाः पुंवदभाषितपुंसकादनुं समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु इति अग्रे पठिष्यते अस्माभिः पुंवदभावविशेषः एवं खलु। गोस्त्रियोरुपसर्जनस्य इत्यनेन नासिका इत्यस्य ह्रस्वः भवति अदन्तत्वं लभ्यते। ततः एतेन सूत्रेण नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इत्यनेन विकल्पेन ङीष् भवति। आदौ स्वाङ्गाचोपसर्जनात् इत्यनेन विकल्पेन ङीष् प्राप्तः भवति परन्तु नक्रोडादिबह्वचः इत्यनेन सिद्ध्यते। एतेन विधीयते पुनः। कथयति व्याख्याता नक्रोडादिबह्वचः इति बह्वचलक्षणङीषं बाधित्वा नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इति विकल्पः एतेन विकल्पः भवति इति भावः एवं खलु। अतः सूत्रे प्रथमं यत्पदं वर्तते नासिका तदन्तस्य इदमुदाहरणं तुङ्गनासिकी तुङ्गनासिका इति विकल्पेन ङीष् अत्र अस्माभिः विहितः। मूले उक्तम् इत्यादि इत्यादिशब्देन अन्यानि अपि उदाहरणानि अत्र ग्राह्याणि। अग्रे व्याख्याता कथयति अन्यानि उदाहरणानि कुम्भोदरी कुम्भोदरा कुम्भ इव उदरं यस्याः अत्रापि विकल्पेन ङीष्। कथयति अत्र बह्वजलक्षणङीषनिषेधं बाधित्वा नाम नक्रोडादिबह्वचः इति बाधित्वा ङीष् विकल्पः। ओष्ठशब्दसम्बद्धम् उदाहरणद्वयं कथयति बिम्बोष्ठी बिम्बोष्ठा सुजङ्घी सुजङ्घा शुभ्रदन्ती शुभ्रदन्ता सुकर्णी सुकर्णा सुशृङ्गी सुशृङ्गा। कथयति ओष्ठादिषु संयोगोपधत्वेपि ङीष् विकल्पः नाम असंयोगोपधात् इति कारणात् इति वचनात् अप्राप्तिः आसीत् ङीष् विकल्पस्य परन्तु एतेन विधीयते। नेह सह नासिकेति मूले उक्तं खलु नेह सह नासिका अनासिका। कथयति सः शब्दः विद्यमानवचनः सह नासिका यस्याः इति विग्रहः अविद्यमाना नासिका यस्याः इति च विग्रहः। इह उभयत्रापि सहनैविद्यमानपूर्वाच्च इति ङीप् निषेधः अग्रे वक्ष्यते अचिरेण पठिष्यते सूत्रं। कथयति न तु नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च इति ङीष् विकल्पः इति भावः एवं खलु। इति इमानि उदाहरणानि। व्याख्याता अग्रे कथयति वक्तव्यमिति मूले उक्तं खलु किमुक्तम् अत्र वृत्तिः अङ्गगात्रकण्ठेभ्यो वक्तव्यम् इति वा ङीष् इति वचनं वक्तव्यम् अङ्गगात्रकण्ठ इति एतेभ्यः शब्देभ्योऽपि वक्तव्यम्। संयोगोपधत्वात् वचनम् अत्र संयोगोपधत्वं वर्तते अतः स्वाङ्गाचोपसर्जनात् संयोगोपधात् इत्यनेन ङीष् विकल्पः न प्राप्नोति अतः एतेभ्यः त्रिभ्यः अपि वक्तव्यम् ङीषः विकल्पः वक्तव्यः। स्वङ्गी स्वङ्गा इति कथयति व्याख्याता कथयति सुशोभनानि अङ्गानि यस्याः इति विग्रहः
एवमेव सुगात्री सुगात्रा, सुकण्ठी सुकण्ठा, शोभनं गात्रं यस्याः, शोभनः कण्ठः यस्याः, एवं विग्रहाः ज्ञेयाः। कथयति वृत्तिग्रन्थस्य मूलं दर्शयति। एतच्चेति, मूले पश्यन्तु, पङ्क्तिं पठामः। एतच्च अनुक्तसमुच्चयार्थेन चकारेण सङ्ग्राह्यम् इति केचित्। तत्र अस्मिन्नेव सूत्रे चकारः पठितः खलु। नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च। एतेन कस्य समुच्चयः कर्तव्यः इति यद्यपि नीष् इत्यादिकम् अत्र स्वीकर्तुं शक्यते, तथापि तत्तु अनुवृत्त्या एव लभ्यते। अतः कस्य अनुक्तसमुच्चयार्थः नाम समुच्चयः कस्य कर्तव्यः इति कृत्वा कस्यापि न कर्तव्यः। नाम अनुवृत्तिपदानां तु प्रकारान्तरेण अत्र लाभः भविष्यति। तर्हि अयं चकारः अत्र कुतः इति चेत् अनुक्तसमुच्चयार्थत्वात् एते अत्र चकारग्रहणेन सङ्ग्राह्याः इति केचन कथयन्ति। अग्रे कथयति भाष्याद्यनुक्तत्वात् अप्रमाणमिति प्रामाणिका इति। नाम भाष्ये अयं विषयः नोक्तः, अनुक्तसमुच्चयादिविषयः वा अथवा वृत्तिकृतायः नाम काशिकाकृतायः यत् सङ्कलनं कृतं तद्वा तद् भाष्ये नोक्तं वर्तते इति कृत्वा तद् अप्रमाणिकं भवति इति प्रामाणिकाः कथयन्ति। प्रामाणिकाः विद्वांसाः कथयन्ति इति भावः। कथयति एवञ्च तन्वङ्गी सुगात्री कलकण्ठी इति अपभ्रंशाः एव इति भावः। नाम एते अपभ्रंशाः एव वर्तन्ते इति तत्र अन्येषां केषाञ्चन विदुषां मतं पुरस्कृत्य दीक्षितेन उक्तम्। अतीव चातुर्येण मयि विषयः यथा न पतितः भवेत्, विद्वांसः मम खण्डनं यथा न कुर्युः, तथा वृत्तिकारं पुरस्कृत्य प्रामाणिकांश्च कांश्चन उक्त्वा तथा प्रतिपादितवान्। के प्रामाणिकाः इति नामग्रहणमपि न कृतम् एवं खलु। अतः क्वचित् ग्रन्थकारस्य विशिष्टा शैली एषा चातुर्येण युक्ता अस्माभिः अवलोकयितुं शक्यते। इदमेव अनुसन्धानञ्च, अनुसन्धानपरकमेव तस्य एतं ग्रन्थं भवन्तः अवगन्तुं शक्नुवन्ति। सिद्धान्तकौमुदीग्रन्थः। अस्तु, अग्रे वार्तिकमस्ति। पुच्छाच्च इति व्याख्याता इङ्गितं करोति। पुच्छाच्चेति कथयति संयोगोपधत्वे अपि पुच्छशब्दात् ङीष्वेति ङीष्वा इति वक्तव्यमित्यर्थः। तदेव स्वाङ्गाच्चोपसर्जनात् असंयोगोपधात् असंयोगोपधात् इति वचनात् प्रकृते अप्राप्तिः आसीत्, तथापि वक्तव्यः। नाम वार्तिकारम्भसामर्थ्यात् उच्यते सुपुच्छी सुपुच्छा इति। शोभनं पुच्छं यस्याः सा सुपुच्छी, सुपुच्छा विकल्पेन भवति ङीष्। एवं खलु। तदनन्तरं पुनः वार्तिकमस्ति। कबरमणिविषशरेभ्यः नित्यम् इति। कबर मणि विष शर एते चत्वारः शब्दाः पठिताः वर्तन्ते। कबर मणि विष शर एवम् एते कबरादयः। कथयति व्याख्याता कबरादिभ्यः परः यः पुच्छशब्दः तदन्तात् नित्यं ङीष् वक्तव्यः इत्यर्थः। कबरं चित्रं पुच्छं, कबरं चित्रं, कबरमर्थात् चित्रं, पुच्छं यस्याः सा कबरपुच्छी मयूरी इत्यादि। व्याख्याता कथयति पुच्छाच्च इति उक्तविकल्पापवादः। कबरम् इत्यस्य व्याख्यानं चित्रमिति इत्यादि इति। मणिपुच्छी वृश्चिकी, मणिपुच्छी वृश्चिकी नैव मणिपुच्छी काचित्, वृश्चिकी विषपुच्छी, मणिपुच्छी मणिः पुच्छे यस्याः सा मणिपुच्छी,
स्यात् काचित् अथवा कश्चन प्राणिविशेषः। वृश्चिकी विषपुच्छी, तस्याः तु पुच्छे विषं भवत्येव, अतः विषपुच्छी भवति वृश्चिकी। सम्यक् अस्ति खलु। जगति कासाञ्चित् तथा व्यवहारः भवति, तत्र लक्षणे अपि इदम् आरोपयितुं शक्यते। यद्यपि एतेन अहं मातृशक्तेः अवमाननं न कुर्वन् अस्मि, परन्तु काश्चन मन्थराकेकैसदृश्यः भवन्ति खलु विषपुच्छयः, विषपुच्छ्यः नाम सर्वत्र विषं प्रसारयितुमेव यत्नं कुर्वन्ति, तादृशीभ्यः प्रयोक्तुं शक्यते। पुल्लिङ्गे चेत् पुल्लिङ्गे प्रयोक्तुं शक्यते विषपुच्छः। अस्तु, शरपुच्छी पक्षिजातिविशेषः। शरः पुच्छे यस्याः सा शरपुच्छी इति एवमपि अत्र इमानि अपि रूपाणि, एतद् वार्तिकसम्बद्धानि अपि रूपाणि, उदाहरणानि द्रष्टव्यानि। सम्यक्। अग्रे पुनः वार्तिकमस्ति। व्याख्याता तत्र इङ्गितं करोति। उपमानादिति मूले उक्तम्, उपमानात् पक्षाच्च पुच्छाच्च इति। कोऽर्थः? कथयति उपमानात् परौ यौ पक्षपुच्छशब्दौ, नाम उपमानवाचकशब्दात् परतः यः पक्षशब्दः अथवा पुच्छशब्दः तदन्तादपि ङीष् इत्यर्थः इति। नित्यमित्येव, नाम गतवार्तिकात् अनुवर्तते इत्यर्थः, तदेव कथयति व्याख्याता। नित्यमित्येवेति, नित्यम् इति अनुवर्तते, एव इत्यर्थः, विकल्पापवादः। तर्हि तत्र उलूकपक्षीशाला कथयति। उलूकः पक्षिविशेषः। उलूकपक्षौ इव पक्षौ पार्श्वे नाम तद् पार्श्वभागद्वयं यदस्ति, यस्याः इति विग्रहः। कथयति सप्तम्युपमानपूर्वपदस्य बहुव्रीहिर्वाच्यः उत्तरपदलोपश्च इति समासः। इदं वार्तिकम् अग्रे पठिष्यते बहुव्रीहिसमासे। तेन समासः भवति। कथयति संयोगोपधत्वादप्राप्ते विधिः, नाम स्वाङ्गाचोपसर्जनादसंयोगोपधादित्यनेन प्राप्तिः नासीत् ङीषः, परन्तु एतेन तु नित्यतया ङीष् विहितः एतेन वार्तिकेन। अतः उलूकपक्षीशाला। उपमानवाचकः उलूकशब्दश्च अत्र स्वीकृतः वर्तते। अग्रे कथयति उलूकपुच्छीसेना। युद्धादिषु तथा व्यूहनिर्माणवेलायाम् एवं रीत्या सेनाकृतिः निर्मीयते स्म। कथयति व्याख्याता उलूकपुच्छमिव पुच्छम्, अर्थात् पश्चिमान्तः यस्याः, पश्चिमान्तः भागः यस्याः इति अवगन्तव्यम् इति विग्रहः। कथयति पूर्वद् बहुव्रीहिः, नाम सप्तम्यवमानपूर्वपदस्य बहुव्रीहिर्वाच्यः उत्तरपदलोपश्चिति अग्रे पठिष्यते। तेन बहुव्रीहिसमासः भवति। पुच्छाच्च इति विकल्पस्य अपवादः, तस्य विकल्पस्य अयम् अपवादो भवति इति भावः। अतः उलूकपुच्छा उलूकपक्षा वा इति न भवति, उलूकपक्षी उलूकपुच्छी इत्येव भवति इति भावः। एवं खलु। आम्, ततः अग्रे अग्रिमं सूत्रं भवति। न क्रोडादिबह्वचः इति। तत्र न इति अव्ययपदं भवति। क्रोडादिबह्वचः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनम् अत्र भवति। विग्रहः ज्ञेयः। व्याख्याता कथयति क्रोडा आदिः यस्य इति क्रोडादिः इत्यस्य विग्रहः उक्तः। बहवः अचः यस्य इति सः बह्वच्। क्रोडादिश्च बह्वच्च इति समाहारद्वन्द्वः। एवं खलु। बहुव्रीहिद्वयगर्भसमाहारद्वन्द्वसमासः वर्तते। सम्यक्। क्रोडादेरिति अत्र किं किम् अनुवर्तते इति चेत् अन्यतो ङीष् इत्यतः ङीष् इत्यनुवर्तते। ततश्च स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्येतस्मात् स्वाङ्गात् उपसर्जनात् इत्येतद्वयमनुवर्तते। स्त्रियां प्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। अग्रे कथयति क्रोडादिर्गणः। एवं खलु। क्रोडादिः कश्चन गणः वर्तते। तत्र केचन शब्दाः सन्ति पठिताः।
ये तत्र शब्दाः सन्ति पठिताः इत्येतदर्थं सकृत् गणपाठं पश्यामः। अत्र गणे क्रोड, नख, खुर, गोख, उख, शिख, बाल, शप, गुद इति एते शब्दाः पठिताः वर्तन्ते। आकृतिगणः एषः वर्तते। समीचीनम्। किं कथयति व्याख्याता? क्रोडादिगणः बफच्च यत् स्वाङ्गं क्रोडादिगणे पठितः यः शब्दः स्वाङ्गभूतः, बफच्च यः शब्दः स्वाङ्गभूतः, तदन्तात् ङीष् न इत्यर्थः। मूले उक्तं खलु क्रोडादेर्बह्वचश्च स्वाङ्गान्न ङीष् इति। एवं खलु। ततः कल्याणक्रोडेति इत्युक्तं। विग्रहः उच्यते कल्याणी क्रोडा यस्याः इति विग्रहः। सम्यक्। अत्र तदेव अग्रे पठिष्यते सूत्रं। स्त्रियाः पुंवदभाषितपुंसकादनु समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु तदेव कथयन्नस्ति। इति कल्याणशब्दस्य पुंवत्वं कल्याणी इत्यस्य पुंवत्वं यदा कृतं तदा स्त्रीप्रत्ययः ततः अपगच्छति, कल्याण इत्येव अवशिष्यते। कल्याण क्रोडा एवं खलु। तदनन्तरं तदेव गोस्त्रियोरुपसर्जनस्य तिनः ह्रस्वः भवति, ततः ङीष् प्राप्तः भवति, सः ङीष् अत्र न भवति। एवं खलु। तस्य निषेधः उच्यते। अतः अदन्तत्वात् टावेव अत्र भवति, कल्याणी क्रोडा इत्येव भवति इति भावः। व्याख्याता कथयति अश्वानामिति मूले उक्तं खलु अश्वानाम् उरः क्रोडा। एवं खलु। अश्वानाम् उरः क्रोडा भवति। तर्हि कल्याणी क्रोडा यस्याः सा का? तर्हि अश्वा काचित् वा इति भाति। अस्तु, अग्रे पश्यामः किं कथयति व्याख्याता। हरदत्तादिमते क्रोडाशब्दः नित्यस्त्रीलिङ्गः उपसर्जनह्रस्वत्वे अदन्ततया स्वाङ्गाचोपसर्जनात् इति प्राप्तः ङीष् निषिध्यते इत्युक्तमेव अग्रे। अमरस्तु न क्रोडं भुजान्तरम् इति स्त्रीत्वं नपुंसकत्वं चाह क्वचित् कोशे पुंस्त्वमपि दृश्यते। क्रोडादिगणे क्रोडा इति प्रातिपदिकं पठ्यते, क्रोडेति प्रातिपदिकं पठ्यते। एवञ्च लिङ्गत्रयेपि उदाहरणं निर्बाधं, नाम लिङ्गत्रयेपि भवति, अतः लिङ्गत्रयेपि वक्तुं शक्यते। कल्याणी क्रोडा यस्याः, कल्याणं क्रोडं यस्याः, कल्याणः क्रोडः यस्याः। लिङ्गभेदकारणात् अर्थभेदस्तु द्रष्टव्यः। तदर्थं कोशाः द्रष्टव्यः। सम्यक्। कोशाः एतदर्थं द्रष्टव्यः नाम तत्र वाङ्मये कस्मिन् कस्मिन् अर्थे शब्दः प्रयुक्तः भवति तस्य सङ्कलनं कृतं भवति, तावदेव व्यवहारः दर्शितः भवति। कथयति आकृतिगणो यं क्रोडादिरिति शेषः। अयम् आकृतिगणः वर्तते। अग्रे सुजघनेति बह्वच उदाहरणमिदम् इति कथयति। एवं खलु। कथयति सुशोभनं जघनं यस्याः इति विग्रहः। जघनं नाम तत्र कटिः अथवा स्त्रीकट्याः पुरोभागः इत्युच्यते। अतः प्रकृते तदेव स्वाङ्गाचोपसर्जनादसंयोगपदः इत्यनेन ङीष् प्राप्तः, परन्तु एतेन निषिद्धः। कुतः? जघन इति शब्दः बह्वच वर्तते, अतः। सम्यक्। इति एतत् सूत्रगतः कश्चन विशेषः भवति। इदानीम् अग्रिमं सूत्रम् आरभेमहि। तत्र सूत्रं वर्तते सह नञ् विद्यमानपूर्वाच्च इति। एवं खलु। सह नञ् विद्यमानपूर्वात् इति पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। सम्यक्। प्रकृते विग्रहः द्रष्टव्यः। सहश्च नञ्च
विद्यमानञ्च सह नै विद्यमानानि सह नै विद्यमानानि पूर्वाणि अथवा पूर्वे सन्ति यस्य तत् सह नै विद्यमानं पूर्वं तस्मात् सह नै विद्यमानं पूर्वात् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः अत्र भवति। ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकात् स्त्रियां प्रत्ययः परश्चैते अधिकाराः अनुवर्तन्ते न क्रोडादिबह्वचः इत्यस्मात् न इत्यनुवर्तते स्वाङ्गाचोपसर्जनादसंयोगपदात् इत्यस्मात् उपसर्जनात् स्वाङ्गात् इत्यनुवर्तते अन्यतो ङीष् इत्यतः ङीष् इत्यनुवर्तते। सूत्रार्थः द्रष्टव्यः मूले किं कथयति इति चेत् सहेत्यादितृकपूर्वान्न ङीष् सहेत्यादयः त्रयः ये पठिताः के सह नै विद्यमान एतद् यदि पूर्वपदत्वेन भवन्ति कस्माच्चित् स्वाङ्गवाचकात् शब्दात् पूर्वं यदि भवन्ति एतेषु कश्चन पूर्वः कस्मिंश्चित् उदाहरणे यदि भवति तर्हि ततः ङीष् न भवति इति भावः। तदेव त्रिकपूर्वात् व्याख्याता कथयति त्रिकपूर्वात् नाम स्वाङ्गादिति शेषः नाम त्रिकपूर्वात् कस्मात् स्वाङ्गात् इति भावः उदाह्रियते। सकेशा मूले अस्ति खलु व्याख्याता इङ्गितं करोति सकेशेति सः केशा यस्याः सः केशाः यस्याः इति बहुव्रीहिः इति एवं खलु केशैः युक्ता वर्तते यः सकेशा वर्तते। कथयति सः शब्दः विद्यमानवचनः नाम विद्यमानवचनः सः शब्दः वर्तते नाम विद्यमानाः वर्तन्ते केशाः यस्यां सा सकेशा। कथयति ओपसर्जनस्य इति स्वभावविकल्पः एवं खलु सः केशा इत्यपि भवितुमर्हति इति भावः सः स्थाने स इति भवति ओपसर्जनस्य इत्यनेन सूत्रेण इति भावः। अग्रे कथयति स्वाङ्गाच्च इति प्राप्तस्य निषेधः स्वाङ्गाचोपसर्जनादसंयोगोपधादित्यनेन ङीष् विकल्पः प्राप्तः तस्य निषेधः उच्यते अतः टावेव भवति इति भावः। कथयति नासिकोदरौष्टुजङ्घः दन्तकर्णशृङ्गाच्च इति ङीष् विकल्पोऽपि अनेन बाध्यते इत्युक्तं स्मारयितुम् उदाहरति विद्यमाननासिका इतः पूर्वम् अकेशा इत्यपि साधनीयं तद्व्याख्यात्रा न चर्चितम्। अविद्यमानाः केशाः यस्याः अकेशाः अत्रापि नाम प्रकृते बहुव्रीहिः भवति नयोस्तीर्थानां वाच्यो वाचोत्तरपदलोपः इति अग्रे पठिष्यते वार्तिकं तेन अत्र समासः भवति। पूर्वं तु तेन सहेति तुल्ययोगे इत्यनेन बहुव्रीहिः समासः भवति तत्सर्वमग्रे वयं पठिष्यामः। प्रकृते अकेशा इत्यत्र अपि बहुव्रीहिः भवति अत्रापि तदेव स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्यनेन सूत्रेण ङीष् प्राप्तः भवति परन्तु एतेन सूत्रेण निषेधः भवति अतः टावेव भवति इति भावः। अधुना एतत् पठन्तु नासिकोदरौष्ठ इति व्याख्यायां नासिकोदरौष्ठ इति ङीष् विकल्पोऽप्यनेन बाध्यते इत्युक्तं स्मारयितुमुदाहरति विद्यमाननासिकेति मूले उक्तं खलु विद्यमाननासिका कथयति विद्यमाना नासिका यस्याः इति बहुव्रीहिः इति अतः अत्रापि स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्यनेन सूत्रेण ङीष् प्राप्तः भवति। तस्य बाधनाय इदमुच्यते सह नै विद्यमानपूर्वः च एवञ्च पूर्वं बाध्यबाधकभावः यावानपि अस्माभिः पठितः पूर्वं नाम नासिकोदरौष्टुजङ्घः दन्तकर्णशृङ्गाच्च इत्यत्र व्याख्यासु सः सर्वोऽपि भवद्भिः इदानीम् अत्र स्फुटतया अवगन्तुं शक्यते क्लेशः एव न स्यात्। यतोहि व्याख्यायां चर्चावेलायां कदाचित् तत्रत्य व्याख्यास्थस्य विचारस्य पूर्णतया अवगमनाय एतस्य सूत्रद्वयस्य अपेक्षा भवति तथापि तत्र व्याख्यात्रा तत्र उक्तमेव नाम अयं निषेधः प्राप्तः भवति अस्य निषेधस्यापि बाधनाय नासिकोदरौष्ठ इत्यादि सूत्रम् इत्यादिकं सर्वम् उक्तम्। अतः एवं कृत्वा वयं पुनः यदि पठिते विषये संशयः भवति तर्हि पुनः एकवारं पूर्वं मूले दृष्टिपातं यदि कुर्मः विषयः पूर्णतया स्पष्टतां गच्छति। भवतु अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 32 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।